ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಕಾರ್ತಿಕ ಶುಕ್ಲದ ಏಕಾದಶಿಯನ್ನು ಕಾರ್ತಿಕ ಏಕಾದಶಿ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ ನಾನು ಮುಂಚಿನ ವಿಡಿಯೋಗಳಲ್ಲಿ ಶಿವದೇವರನ್ನು ಮತ್ತು ಶ್ರೀ ದೇವರನ್ನು ಕಾರ್ತಿಕ ಮಾಸದಲ್ಲಿ ಆರಾಧಿಸಿದರೆ ಅಧಿಕ ಫಲ ಸಿಗುತ್ತದೆ ಎಂದು ಹೇಳಿದ್ದೆ ಹಾಗಾಗಿ ಈ ಏಕಾದಶಿ ಎಂದು ಈ ಮಂತ್ರವನ್ನು ತಪ್ಪದೆ ಮೂರು ಹೊತ್ತು ಕೇಳಿ ಈ ದಿನ ಶ್ರೀ ಶ್ರೀವಿಷ್ಣುದೇವರು ಯೋಗನಿದ್ದೆಯಿಂದ ಹೇಳ್ತಾರೆ ಹಾಗಾಗಿ ಈ ಏಕಾದಶಿಯನ್ನು ದೇವೋತ್ಥಾನ ಏಕಾದಶಿ ಎಂದು ಕೂಡ ಕರೆಯಲಾಗುತ್ತದೆ ಇವತ್ತು ಈ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಸಿಟ್ಟು ಕಡಿಮೆಯಾಗಿ ಮನಸ್ಸು ಶಾಂತವಾಗ್ತದೆ ಕಷ್ಟ ದುಃಖ ಮತ್ತು ದುಷ್ಟಶಕ್ತಿ ನಾಶವಾಗ್ತದೆ ಮಕ್ಕಳಿಗೆ ಉತ್ತಮ ಭವಿಷ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಜೀವನದಲ್ಲಿ ಬಂದ ವಿಘ್ನಗಳು ನಾಶವಾಗಿ ಹೋಗುತ್ತವೆ ಈ ದಿನದಂದು ತುಳಸಿ ತಾಯಿಯನ್ನು ತಪ್ಪದೆ ಪೂಜಿಸಿ ಮತ್ತು ಲಕ್ಷ್ಮೀನಾರಾಯಣರ ಪೂಜೆಗೆ ತುಳಸಿ ಮಾಲೆ ಅಥವಾ ತುಳಸಿದಳಗಳನ್ನು ಉಪಯೋಗಿಸಿ ಮೂರು ದೇವರಿಗೂ ಸೇವಂತಿಗೆ ಹೂವು ಮತ್ತು ತುಳಸಿದಳಗಳನ್ನು ಇಡಿ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ತುಂಗಾ ಎಂದರೇನು ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ ಉಗ್ರ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಮುತ್ತು ಬಾಳಿಕಾಯಿ ಮುತ್ತು ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ತಪ್ಪದೆ ಮೂರು ಹೊತ್ತು ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ ಉತ್ಥಾನ ಎಂದರೇನು ಎ ಕುಳಿತುಕೊಳ್ಳುವುದು ಬಿ ನಿದ್ದೆ ಮಾಡುವುದು ಸಿ ನೋಡುವುದು ಡಿ ನಿದ್ದೆಯಿಂದ ಎದ್ದೇಳುವುದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ದೇವೋತ್ಥಾನ ಏಕಾದಶಿ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಸಂಕರ್ಷಣಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ all ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಓಂ ಅಂ ವಾಸುದೇವಾಯ ನಮಃ ಓಂ ಆಂ ಸಂಕರ್ಶಣಾಯ ನಮಃ ಓಂ ಅಂ ಪ್ರದ್ಯುಮ್ನಾಯ ನಮಃ ಓಂ ಅಹಾ ಅನiruddhay namaha ಓಂ ಅಂ ವಾಸುದೇವಾಯ ನಮಃ ಓಂ ಆಂ ಸಂಕರ್ಶಣಾಯ ನಮಃ ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ प्रद्युम्नाय नमः ॐ अह अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अह अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अह अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अह अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अह अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अह अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अह अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अह अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अहा, अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ अं वासुदेवाय नमः ॐ आं सङ्कर्षणाय नमः ॐ अं प्रद्युम्नाय नमः ॐ अः अनिरुद्धाय नमः